श्रीगुरुभ्यो नमः। हरिः ओं। श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं ईशानादिब्रह्ममय्यै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दம் 5 அத்தியாயம் 29. ओम नमः चण्डिकायै। व्यासोवाच वरदानमिदं तस्य दानवस्य शिवार्पितम् अद्यद्भुततरं राजन् शृणु तद्ब्रवीम्यहं तस्य देहात्र रक्तबिन्दुः यदा पतति भूतले समुत्पतन्ति दैतेयाः तद्रूपात् तत्पराक्रमाः असङ्ख्याता महावीर्या दानवा रक्तसम्भवाः प्रभवन् विधि रुद्रेण दत्तोऽस्त्यद्भुतो वरः स तेन वरदानेन दर्पितक्रोधसंयुतः अभ्यगात् तरसा सङ्ख्ये हन्तुं देवीं सकालिकाम्। स दृष्ट्वा वैष्णवीं शक्तिं गरुडोपरि संस्थितां शक्त्या जगान दैत्येन्द्रः तां वै कमललोचनां गदया वारयामास। शक्ति सा शक्तिसंयुता अताडयच्च चक्रेण रक्तबीजं महासुरं रथाङ्गहतदेहात् बहुशुस्रावशोणितं वज्राहतगिरे शृङ्गान् निर्जरा इव गौरिकाः यत्र तत्र यदा भूमौ पतन्ति रक्तबिन्दवः समुत्तस्तु तदाकाराः पुरुषश्च सहस्रशः हैद्रीतमसुरं घोरं वज्रेणापि जगान च रक्तबीजं कृताविट्ट निःशशारशोणितं ततस्तत्क्षतदा जाता रक्तबीजाह्यनेकशः तद्वीर्या ब्रह्माणि ब्रह्मदण्डेन कुपितहनद्भृशं माहेश्वरि त्रिशूलेन धारयामास दानवं नारसिंहेनकाकादैः तं विव्याध महासुरम् अहनत् तुण्डकातेन क्रुद्धातं राक्षसादमं कौमारी च तथा शक्त्या वक्षस्येन मताडयत् सोऽपि क्रुद्ध सरसारैः पिबेद निशितैच्छदाः गदाशक्तिप्रहारैस्तु मातृशर्वा पृथक् पृथक् शक्त्यस्तं शरगादैः विव्यतुस्तत्प्रकोपिताः तस्य शस्त्राणि चिच्छेद चण्डिका स्वशरैषितैः जगानान्यैश्च विशिखैः तं देवी कुपिता वृषं तस्य देहाच्च शुश्रावरुधिरं बहुधा रक्तबीजै जगद्व्याप्तं रुधिरौघसमुद्भवैः सन्नद्धैः सायुधैः कामं कुर्वद्भिर्युद्धमद्भुतं प्रहरतश्च तान् दृष्ट्वा रक्तबीजाननेकशः भयभीतासुरास्त्रेषुर्विषण्णा शोककर्षिताः गतमध्यक्षयं दैत्या गमिष्यन्ति सहस्रशः महाकाया महावीर्या दानवा रक्तसम्भवाः एकैव चण्डिकात्रास्ति तथा काली च मातरः एताभिर्दानवा सर्वे ते जेतौ कष्टमेव तत् निशुम्भो वा दशुम्भो वा सहसा फलसंवृतः आगमिष्यति सङ्ग्रामे ततो नर्तो महान् भवेत्। व्यासोवाच एवं देवा भयोद्विग्नाः चिन्ता मा पुर्महत्तरम् चामुण्डे कुरु विस्तीर्णं वदनं त्वरिता भृशं मच्छस्त्रपादसम्भूतं रुधिरं पिबसत्वरा भक्षयन्ति चररणे दानवा नद्य कामतः हनिष्यामि शरैस्तीक्ष्णैः कदासि मुसलैस्तथा तथा कुरु विशालाक्षी पानं तद्रुद्रस्य च बिन्दुमात्रं यथा भूम्यां न पतेदपि साम्प्रतं भक्ष्यमाणा तथा दैत्या न चोत्पत्स्यन्ति चापरे एवमेषां क्षयो नूनं भविष्यन्ति न चान्यथा खादयिष्याम्यहं दैत्यं त्वं भक्षय च तत्वर सत्वरा पिबन्ति क्षतजं सर्वं यतमानारि संक्षये इत्थं दैत्यक्षयं कृत्वा दत्त्वा राज्यं सुरालयम् इन्द्राय सुस्थिरं सर्वं गमिष्यामो यथा सुखम्। व्यासोवाच इत्युक्ताम्बिकया देवी चामुण्डा चण्डविक्रमा बभौ च शतजं सर्वं रक्तबीजशरीरजम् अम्बिका तं जगानायु खड्गेन मुसलेन च चखाददेहशकलां चामुण्डा तान् कृशोदरी सोऽपि क्रुद्धो गदाकादैः चामुण्डां समकादयत् तथापि सा पपावाशु शतजं तमपक्षयत् योन्ये रुधिरजात् क्रूर रक्तबीजा महाबलः तेऽपि निष्पातितो सर्वे भक्षिता कदशोणि
शोणिताः कृत्रिमभक्षिताः सर्वे यस्तु स्वाभाविकोऽसुराः सोऽपि प्रभातितो हत्वा खड्गेन अतिविकण्डितः रक्तबीजे हते रौद्रे ये चान्ये दानवारणे पलायनं ततः कृत्वा कदास्ते हाहेति विब्रुवन्तस्ते शुम्भं प्रोचु सविह्वलाः रुधिरा रक्तदेहाश्च विगतास्त्रविचेतसः राजन्नम्बिकया रक्तबीजोऽसौ विनिपातितः चामुण्डा तस्य देहात् बभौ सर्वं च शोणितं ये चान्ये दानवाशूरा वाहनेनातिरंहसा सिंहेन निहता सर्वे काल्या च भक्षिता परे वयं त्वां गतितुं राजन्नागता युद्धचेष्टितां चरितं च तथा देव्याः संग्रामे परम अद्भुतम् अजेयेयं महाराज सर्वथा दैत्यदानवैः गन्धर्वासुरयक्षैश्च पन्नघोरकराक्षसैः अन्या तत्र गता देव्य इन्द्राणि प्रमुखा वृषं युध्यमाना महाराज ताभिः सर्वं हतं सैन्यं दानवानां वरायुधैः रक्तबीजोऽपि राजेन्द्र तरसा विनिपातितः एकापि दुःसहा देवी किं पुनस्ताभिरन्विता सिंहोऽपि हन्ति संग्रामे राक्षसानमिदप्रभः हतो विचार्य सचिवैः यदुक्तं तद्विधीयतां न वैरमनया युक्तं सन्धिरेव सुखप्रदः आश्चर्यमेतदखिलं यन्नारी हन्ति राक्षसान् रक्तबीजोऽपि निहतः पीतं तस्याभिशोणितम् अन्ये निपातिता दैत्याः संग्रामे अंबिकया नृप चामुण्डया च मांसं वै भक्षितं सकलं रणे वरं पातालगमनं तस्या सेवा तवा वरात् न तु युद्धं महाराज कार्यम्बिकया सह न नारी प्राकृता हेषा देवकार्यार्थसाधिनी मायेयं प्रबला देवी क्षपयन्ति यमुत्थिता व्यासोवाच इति तेषां वचस्तथ्यं श्रुत्वा कालविमोहितः मुमुर्षु प्रत्युवाचेदं भृम्बा प्रस्फुरितातरः शुम्भोवाच यूयं गच्छत पातालं शरणं वा भयातुराः हनिष्याम्यहमद्यैव ताश्च समुद्यतः जित्वा सर्वान् सुरानाजौ कृत्वा राज्यं सुपुष्कलं कथं नारी भयोद्विग्नः पातालं प्रविशाम्यहं निहत्य पार्षदान् सर्वान् रक्तबीजमुखान् रणे प्राणत्राणाय गच्छामि हित्वा किं विपुलं यशः मरणं त्वनिवार्यं वै प्राणिनां कालकल्पितं तद्भयं निशुम्बाहं गमिष्यामि रथारूढो रणाजरे हत्वा तामगमिष्यामि न गमिष्यामि चान्यथा त्वं तु सेनायुतो वीरपार्श्वग्राहो भवस्व मे तरसा तां शरैस्तीक्ष्णैः नारीं नययमालये निशुम्भोवाच अहमद्य गमिष्यामि गत्वा दृष्टाञ्च कालिकाम् आगमिष्याम्यहं शीघ्रं गृहीत्वा तामदाम्बिकं मा चिन्तां कुरु राजेन्द्र वराकायास्तु कारणे क्वैषा भावा क्व मे बाहो वीर्यं विश्वशङ्करं त्यक्त्वार्तिं विपुलां प्रातः पुङ्क्ष्वा भोगाननुत्तमान् आनयिष्याम्यहं कामं मानिनीं मानसंयुताम् मयि तिष्ठति ते राजन्न युक्तं गमनं रणे गत्वाह मानयिष्यामि तवार्थे वै जयश्रियं व्यासोवाच इत्युक्त्वा भ्रातरं ज्येष्ठं कनीयां फलगर्वितः रथमास्थाय विपुलं सन्नद्ध स्वबलावृतः जगाम तरसा तूर्णिं शङ्करे कृतमङ्गलः संस्तुतो बन्दिसूतैश्च सायुधस्य परिष्करः इति श्रीमद्देवी भागवत महापुराणे अष्टादशसहस्रायां संहितायां पंचमस्कन्धे देव्या सह युद्धकरणाय निशुम्भप्रयाणं नाम एकोनत्रिंशोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।